समलंकृता रसवती आकाशवाणी प्रिया कं नो कर्षति माननीयमनुजम् गीर्वाणवाणी प्रियम्। स्वागतम् अत्र भवतां संस्कृतानुरागिणां श्रोतॄणाम् आकाशवाण्याः संस्कृत साप्ताहिकी कार्यक्रमे। संस्कृत साप्ताहिकी कार्यक्रमस्य नूतनम् अंकम् आदाय अद्य भवतीनां च मनोरञ्जनार्था उपस्थिता इयं कार्यक्रम प्रस्तोत्री साधना शर्मा। भो जिज्ञासवः श्रोतारः किम् अस्ति सत्यम् शृण्वन्तु सुभाषितं प्रस्तौति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। सत्यं धर्मस्तपो योगः सत्यं धर्मः सनातनः सत्यं यज्ञः परः प्रोक्तः सर्वं सत्ये प्रतिष्ठितम्। सत्य ही धर्म, तप और योग है। सत्य ही सनातन ब्रह्म है। सत्य को ही परम यज्ञ कहा गया है तथा सब कुछ सत्य पर ही टिका हुआ है। सत्ये एव गतिः। इयं गतिः का? गतिस्त्वं त्वमेका भवानी इति स्तुतिं भवान्यष्टकं मधुरेण स्वरेण गायति अस्माकं सहयोगी दिव्यानंद झा। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रणष्टः सदाहं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं त्वमेका भवानी। अहो भक्ति भावाप्लाविताः वयं जागरूकाः श्रोतारः। साप्ताहिक्यो वार्ताः अस्ति कार्यक्रमस्य अग्रे प्रभागे। अस्मिन् प्रभागे प्रसार्यमाणाः देश विदेशस्तरीयाः वार्ताः प्रस्तूयन्ते। वार्तां प्रस्तौति मम सहयोगी पुरुषोत्तम शर्मा। रूसस्य राष्ट्रपतिः व्लादिमीर पुतिन इत्यसौ अवोचत् यत् भारतं बहुध्रुवीय विश्वस्य तादृशं सशक्तं केन्द्रमस्ति यस्य विदेशनीतिः प्राथमिकता च रूसेन सममेव विद्यन्ते। भारतयात्रायाः प्राक् व्लादिमीर पुतिन इत्यमुना उक्तं परस्पर सहभागितया देशद्वयस्य वास्तविक लाभः अभवत्। द्विपक्षीय व्यापारे प्रगतिः सञ्जाता। उभयोः ऊर्जसः नवाचारस्य अन्तरिक्षस्य अथ च कोरोना वैक्सीन इति औषधोत्पादन क्षेत्रस्य सम्बन्धाः समेधन्ते। अवधेयं यत् राष्ट्रपतिः पुतिनः भारत रूस शिखर सम्मेलने सहभागाय सोमवासरे राजधानीं नवदिल्लीम् आगमिष्यति। स्वास्थ्य मन्त्रालयेन कोविड महामार्याः ओमिक्रॉन इत्याख्यं नूतन संक्रमणं निध्याय विदेशेभ्यः भारतं प्रत्यागतेभ्यः यात्रिभ्यः दिङ्निर्देशाः संशोधिताः। एते निर्देशाः दिसम्बर प्रथमदिनात् प्रवर्तिताः। प्रशासनेन शीतकालिके सत्रे महत्वपूर्ण निर्णयाः स्वीकृताः। सर्वादौ संसदः प्रवर्तमाने शीतकालिके सत्रस्य प्रथमे दिने एव संसदः सदनद्वये कृषिविधीनां निरसन सम्बद्धानि विधेयकानि पारितानि आसन्। अनन्तरं तिस्रः कृषिविधयः निरस्तीकर्तुम् अधिसूचना राजपत्रे प्रकाशनाय अपि प्रख्यापिता। राष्ट्रिय मानवाधिकारायोगेन बिहारस्य मुजफ्फरपुरे एकस्मिन् शासकीय चिकित्सालये
सुप्ताबिन्दु शल्यकर्मणः अनन्तरं दृष्टौ बाधाप्रकरणे राज्यप्रशासनं परिपृष्टम्। आयोगेन वार्ताभिकरणेषु प्रचारस्य माध्यमेन स्वतः संज्ञानं विधाय कार्याचरणं विहितम्। भारत न्यूजीलैण्ड दलयोः क्रिकेट निकष श्रृंखलाया द्वितीयान्तिमा स्पर्धा मुम्बय्यां प्रवर्तते। ऋतुपरिवर्तनं निध्याय वर्षायाः सम्भावना अस्ति। इतः प्राक् उत्तरप्रदेशस्य कानपुरे क्रीडिता श्रृंखलाया प्रथमा स्पर्धा परिणामरहिता अवर्तत। दलस्य नूतन प्रशिक्षकस्य राहुल द्रविड़ इत्यस्य नेतृत्वे प्रथमेयं श्रृंखला वर्तते। साप्ताहिकी वार्ताः श्रुताः अस्माभिः। संस्कृत साप्ताहिक्याः अद्यतन संस्करणे सागर विश्वविद्यालये संस्कृत विभागस्य सहायक आचार्येण नौनिहाल गौतमेन सह संवादं स्थापयति अस्माकं सहयोगी युवराज भट्टराई। नमो नमः। अद्य अस्माभिः साकं संवादार्थम् उपस्थितो वर्तते संस्कृत वाङ्मय कोविदः संस्कृत संस्कृति समाराधन तत्परः स्वामी विवेकानंद युव सम्मान सन्निभैः भूरि पुरस्कारैः पुरस्कृतः प्रख्यातः संस्कृत विद्वान् डॉक्टर नौनिहाल गौतम वर्यः, यो हि मध्यप्रदेशस्य सागरस्थे डॉक्टर हरिसिंह गौर विश्वविद्यालये संस्कृत विभागे सहायकाचार्यरूपेण कार्यपरो वर्तते। मान्य महोदय, स्वागतमस्ति भवते संस्कृत साप्ताहिकी कार्यक्रमेऽस्मिन्। नितरां प्रीतोऽस्मि भवतः सत्कारेण। धन्यवादाः भवतेऽपि युवकवे युवराजवर्य। महोदय, भवान् खलु विश्वविद्यालयीयः अध्यापकः। अहं ज्ञातुमिच्छामि यत् विश्वविद्यालयेषु युवच्छात्राणां संस्कृताध्ययनं प्रति कीदृशः दृष्टिकोणः भवति? कृपया संक्षिप्य प्रतिपादयतु। शोभनः प्रश्नः उत्थापितः भवता। अहं डॉक्टर हरिसिंह गौर विश्वविद्यालये अध्यापनं करोमि। अयं हि केन्द्रीय विश्वविद्यालयः। अत्र प्रवेशपरीक्षा माध्यमेन छात्राणां प्रवेशः भवति। ये यं विषयम् इच्छन्ति तं विषयं पठन्ति। अतः संस्कृताध्ययनाय इच्छुकाः छात्राः एव संस्कृतविषये प्रवेशं स्वीकुर्वन्ति। एतादृशाः छात्राः अपि बहवः सन्ति। पुनः केन्द्रीय विश्वविद्यालये ऐच्छिकं प्रश्नपत्रं स्वीकरणीयं भवति। तच्च प्रश्नपत्रं अन्यविषयस्य भवेत् इति विधानम् अस्ति। तत्र तु पूर्णरूपेण छात्राणाम् इच्छा एव प्रवेशे कारणं भवति। तत्रापि अन्यं विषयं पठन्तः छात्राः संस्कृतं पठनाय आगच्छन्ति। विज्ञानविषयान् पठन्तः छात्राः आगच्छन्ति। ते च संस्कृतवाङ्मये विद्यमानस्य स्वविषयसम्बन्धि ज्ञानस्य सम्बन्धे जिज्ञासवः भवन्ति। अतः संस्कृतं प्रति नवीनः कश्चन दृष्टिकोणः यूनां विद्यते। तत्र संस्कृतं ज्ञानविज्ञानपरिपूर्णवाङ्मयम् इति मुख्यरूपेण तेषां धारणा भवति। अपि च संस्कृतभारती प्रभृति संस्थाभिः कृतेन संस्कृतस्य प्रचारेण संस्कृतविषयकाः बहवः प्रवादाः निराकृताः सन्ति। डॉक्टर गौतम वर्य, एतत्तु विदितमेव यत् भवान् संस्कृतस्य मूर्धन्यविद्वान् अस्ति। किन्तु अहं ज्ञातुमिच्छामि यत् भवती संस्कृतसाहित्याध्ययनस्य प्रवृत्तिः प्रारम्भे कथं जागरिता? कृपया श्रोतृजनेभ्यः प्रोच्यताम्, येन युवकाः अपि प्रेरिताः भवेयुः। श्रीमन् बाल्ये एव मया संस्कृतश्लोकाः बहुशः श्रुताः कण्ठस्थीकृताश्च। तदा पूजायाः कृते संस्कृतं भवति इति प्रतीतम्। अनन्तरं माध्यमिककक्षासु संस्कृतं पठितं। तत्र च अन्यविषयेभ्यः संस्कृतं सरलम् इति अनुभूतम्। परास्नातककक्षायां विस्तरेण संस्कृतसाहित्यम् अधीतम्। तत्र च काव्यामृतरसेन अहं परिचितो अभूवम्। ततः शनैः रुचिः वृद्धिं गता। अनेन च ज्ञानविज्ञानभाण्डारं संस्कृतवाङ्मयं महत् इति ज्ञातम्। साम्प्रतं संस्कृतसाहित्यस्य विविधपक्षेषु शोधकरणे मम प्रवृत्तिः वर्तते। मान्यवर, आधुनिके परिवेशे शिक्षा जगति नैके नूतनाः विषयाः उदिताः च सन्ति, यत्र युवा वर्गस्य आकर्षणम् अधिकं दृश्यते। तर्हि युवजनाः किमर्थं तान् आधुनिकान् विषयान् त्यक्त्वा संस्कृतं पठेयुः इति विषये अध्यापकत्वेन किमस्ति भवतः मन्तव्यं, किञ्च समाधानम्? साधु, प्रासङ्गिकः प्रश्नः भवता उत्थापितः। एतत् सत्यं यत् विश्वविद्यालयेषु बहवो विषयाः सन्ति, नवीनाश्चापि उदीयमानाः सन्ति। केचन पुरातनविषयाः अपि नवीनरूपेण प्रस्तूयमानाः सन्ति। यूनाम् आकर्षणं तत्र वर्तते। कारणम् अस्ति मुख्यरूपेण वृत्तिः, आजीविका वा। केचन रुच्यभावेऽपि तान् विषयान् स्वीकुर्वन्ति वृत्तिलाभाय। अतः येषां साहित्ये रुचिः तैः तु प्रथमतः सरसं साहित्यम् आस्वादयितुं संस्कृतं पठनीयम्। पुनः संस्कृते अपि
आजीविकायाः विविधाः अवसराः समुत्पन्नाः दृश्यन्ते। न केवलं भारतदेशे अपितु विदेशेषु अपि संस्कृतस्य शिक्षा दीयते। यत्र अन्यासां भाषाणां वृत्तेः अवसराः सन्ति तत्र संस्कृतस्यापि अवसराः विकसमानाः सन्ति। अतः साहित्याध्ययनदृष्ट्या तु संस्कृतं पठनीयम् एव। वृत्तीनामपि अवसराः तत्र सन्ति, अतः संस्कृतं पठनीयम्। अपि च नवीनराष्ट्रियशिक्षानीतौ संस्कृतस्य कृते बहवः अवसराः दृश्यन्ते। तत्र संस्कृतस्य ज्ञानविज्ञानपक्षस्य महान् आकाशः वर्तते। महोदय, अस्माभिः दृश्यते यत् अद्यतनसमये यत्र अन्यासु भाषासु प्रभूतमात्रायां नित्यनूतनसाहित्यरचना नवयुवकैः क्रियते, तत्रैव संस्कृतभाषायां साहित्यलेखनक्षेत्रे नवयुवकानां भूमिकां कथं पश्यति भवान्? कृपया श्रोतृजनान् सूचयतु। आम्, सम्यक् प्रश्नः भवतः। संस्कृते प्रौढाः साहित्यकाराः बहवः सन्ति। अभिराज राजेन्द्रमिश्रसदृशाः महाकवयः रसपेशलानि काव्यानि कुर्वाणाः संस्कृतसाहित्यश्रीं वर्धयन्तः सन्ति। अन्यासां भाषाणाम् अपेक्षया संस्कृते यूनां साहित्यकाराणां संख्या न समीचीना, युवतीनां तु चिन्तनीया एव। किन्तु अत्र इदम् अवधेयं यत् संख्या कामं न्यूना वर्तते, किन्तु तेषां रचनासु गाम्भीर्यं, नवीनत्वं, वैविध्यं, सौन्दर्यं च विद्यन्ते। पुनः संस्कृते बहव्यः पत्रिकाः प्रकाश्यन्ते। तासु पत्रिकासु यूनां रचनाकाराणां रचनाः प्रकाशिताः भवन्ति। भवान् स्वयमेव युवा, कविश्चापि। अध्यापकत्वेन वक्तुम् इच्छामि यत् प्रौढाः काव्यज्ञाः युवकान् प्रेरयन्तु, उपदिशन्तु, शिक्षयन्तु, पुरस्कुर्वन्तु च। अन्ते च अहं प्रष्टुकामोऽस्मि यत् नवयुवकान् संस्कृतविषयस्य अध्यापनसमये कीदृशं समाह्वानं भवता सम्मुखीक्रियते, कृपया प्रोच्यताम्। आम्, विश्वविद्यालये अहं शिक्षकः। तत्र युवभिः प्रतिदिनं सम्पर्कः भवति। प्रथमं तावत् तेषां प्रश्नाः, जिज्ञासाः, कुतूहलं च अस्माभिः समाधेयानि भवन्ति। ततः वृत्तिं भविष्यं चाधिकृत्य तेषां निर्देशनं करणीयं भवति। अस्मिन् एव अन्तराले संस्कृतस्य महत्त्वं, संस्कृते विद्यमानं महद् आकाशं, ज्ञानविज्ञानपरम्पराणां वितानं प्रस्तूय अभिमुखीकरोमि संस्कृतस्य गभीराध्ययनाय। शिक्षकैः विद्यार्थिनां हिताय तत्परैः भाव्यम् इति अहं चिन्तयामि। विद्यार्थिभ्यः ज्ञानेन सह अवसराः उपलब्धाः भवेयुः इति विषये शिक्षकैः यतनीयम्। मान्य महोदय, भवता अस्माभिः साकं सम्भाषणार्थं नैजः समयः कल्पितः, तदर्थं भवते भूरि भूरि धन्यवादाः। भवतेऽपि युवकवये आकाशवाण्यै संस्कृतसाप्ताहिकी दलाय च मम पक्षतः शुभकामनाः, धन्यवादाश्च। नमो नमः। ज्ञानवर्धकेन साक्षात्कारेण वयं लाभान्विताः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। अग्रे संस्कृतसम्बद्धाः गतिविधयः श्रावयति अस्माकं सहयोगी युवराज भट्टराई। महाराष्ट्रस्य कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य ऐषमो वर्षीयाणि प्रवेश आवेदनपत्राणि प्रकाशितानि सन्ति। संस्कृत अध्येतारः विद्यार्थिनः उपशास्त्री, शास्त्री, आचार्य कक्षानां कृते डिसेम्बर 12 यावत् निर्दण्डं प्रवेश आवेदनपत्रं प्रपूरयितुं शक्ष्यन्ति। तदनु आवेदनपत्र प्रपूरकैः छात्रैः निर्धारितं दण्डशुल्कं प्रदेयं भविष्यति। ध्यानास्पदमस्ति यत् आवेदनपत्राणि अन्तर्जालीय माध्यमेन एव भरणीयानि सन्ति। संस्कृत जगतः समस्ताः वार्ताः ज्ञाताः अस्माभिः। इदानीं बालमनोवल्लरी प्रभागे अहमेव बालानां कृते पानी बरसा छम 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 इति हिंदी कवितायाः अनुवादं श्रावयामि। बालाः, अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः
अस्ति जलं वर्षति छम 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 जलं वर्षति छम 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 जलं वर्षति छम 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 नीत्वा छत्रं यामो वयम् पादः स्खलितः पतिताहम् निम्नं छत्रम् ऊर्ध्वमहम् छम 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 जलं वर्षति छम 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 नीत्वा छत्रं यामो वयम् पादः स्खलितः पतिताहम् निम्नं छत्रम् ऊर्ध्वमहम् छम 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 छम। बालाः एव वस्तुतः देशस्य समन्वेतारः सन्ति। इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागं श्रोतुम् अग्रेसरामः। अद्य त्रयीं भाषाम् अवलम्ब्य पञ्चवाक्यानि शिक्षयति अस्माकं सहयोगिनी मुदिता बेतालः। प्रथमं वाक्यमस्ति भारतीय नौसेना ऐतिह्यं 400 वर्ष पुरातनमस्ति। पहला वाक्य है भारतीय नौसेना का इतिहास 400 साल पुराना है। राजस्थानी में भारतीय नौसेना रो इतिहास 400 साल पुराणो है। द्वितीयं वाक्यमस्ति डिसेम्बर मासस्य चतुर्थे दिने नौसेना दिवसः परिपाल्यते। दूसरा वाक्य है 4 दिसंबर को भारतीय नौसेना दिवस मनाया जाता है। राजस्थानी में 4 दिसंबर रा भारतीय नौसेना दिवस मनायो जावे। तृतीयं वाक्यमस्ति 12,1600तमे वर्षे ईस्ट इंडिया कंपनी इत्यनेन समवायेन भारतीय नौसेना संगठिता। तीसरा वाक्य है सन 1612 ईस्वी में ईस्ट इंडिया कंपनी ने इसकी स्थापना की थी। राजस्थानी में इरी स्थापना सन 1612 ईस्वी मोए ईस्ट इंडिया कंपनी कीनी। चतुर्थं वाक्यमस्ति शन्नो वरुणः भारतीय नौसेनायाः ध्येय वाक्यमस्ति। चौथा वाक्य है शन्नो वरुणः भारतीय नौसेना का ध्येय वाक्य है। राजस्थानी में शन्नो वरुणः भारतीय नौसेनारो ध्येय वाक्य है। पंचमं वाक्यमस्ति इदं वाक्यं तैत्तरीयोपनिषदः शांति प्रार्थनायाः स्वीकृतम्। पांचवा वाक्य है यह वाक्य तैत्तरीय उपनिषद के शांति प्रार्थना से लिया गया है। राजस्थानी में ओ वाक्य तैत्तरीय उपनिषदरा शांति प्रार्थनासु संकलित कीनी गियो। धन्यवादाः। अवलोकितम् अस्माभिः विभिन्नेषु ऐक्यम्। सम्प्रति प्रस्तूयते अन्वीक्षकी प्रभागः। अस्मिन् प्रवर्तमान सप्ताहे घटिताः ऐतिहासिक्यः वृत्तान्ताः स्मर्यन्ते। श्रूयन्तां तावत् अवलोकितम् अस्माभिः विभिन्नेषु ऐक्यम्। सम्प्रति प्रस्तूयते अन्वीक्षकी प्रभागः। अस्मिन् प्रवर्तमान सप्ताहे घटिताः ऐतिहासिक्यः वृत्तान्ताः स्मर्यन्ते। श्रूयन्तां तावत् डिसेम्बर मासस्य 2 दिनाङ्के विश्व जनसंख्या नियन्त्रण दिवसः। डिसेम्बर मासस्य 3 दिनाङ्के विश्व दिव्याङ्गजन दिवसः। डिसेम्बर मासस्य 3 एव दिनाङ्के राजेन्द्र प्रसाद जयन्ती अपि आसीत्। डिसेम्बर मासस्य 3 दिनाङ्के 84,अधिक-1800 इति वर्षे तेषां जन्म अभवत्। सहृदयाः श्रोतारः साम्प्रतं सम्प्राप्ता भवदीय प्रतिक्रिया सम्प्रेषण वेला। भवतां सम्प्रेष्यमाणैः सन्देशैः वयं प्रेरिताः भवामः। संस्कृत साप्ताहिक्याः विषये स्वीयाः भावनाः प्रेषयितुम् अर्हन्ति भवन्तः। अस्माकम् ईमेल सङ्केतः वर्तते sanskritasaptahiki@gmail.com। प्रियाः श्रोतारः अनेन सहैव अस्य अङ्कस्य समापनवेला समापन्ना। अभिनवैः अङ्कैः सह पुनरागमिष्यामः। तावत् शुभं मङ्गलम्।